नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्य राजधान्याम् अनन्तपुरी नगर्यां द्वितीयवैद्यकीयकलाशालायाः आरम्भाय अनुमतिः दातव्या इति स्वास्थ्यमन्त्री श्री के मुरलीधरन् महोदयः केन्द्र स्वास्थ्यमन्त्रिणं श्री JP नड्डा महोदयम् ऑनलाइन द्वारा कृतव्यवहारे अपेक्षां कृतवान् अस्ति। यदर्थं 50-100 कोटि रूप्यकाणां वित्तसाहाय्यं सत्वरमेव अनुवदनीयम् इति सः अभ्यर्थितवान् च। अस्मिन् अध्ययनवर्षे एव वैद्यकीयशालायां छात्राणां प्रवेशनार्थं निर्णयः करणीयः इति च सः प्रास्थौत्। भारतं दशसहस्रं वैद्यकीय पठनस्थानानि सज्जीकर्तुं 15,000 कोटि रूप्यकाणि केन्द्रसर्वकारः व्ययीकरिष्यति। केरळराज्यस्य स्वास्थ्यमेखलायाम् आवश्यकं वित्तं दातुं केन्द्रसर्वकारः प्रतिज्ञाबद्धः इति JP नड्डा महोदयः श्री मुरलीधर महोदयं निवेदितवान्। केरळराज्ये अधीतमासे विपक्षनेतुः श्री पिनराई विजयन् महोदयस्य गृहे परिशोधनार्थम् आगतान् ED संघकर्मकरान् आक्रमितुं प्रेरितवन्तः इति व्यवहारे CPM राज्य मुख्य कार्यदर्शी श्री गोविंदन, CPM जिला कार्यदर्शी MLA च श्री V जोय् महोदयः, CK हरीन्द्रन् MLA प्रभृतीनां योगदानं विरुद्ध्य अन्वेषणं कर्तुं प्रत्येक अन्वेषणसंघः निश्चिगाय। एतदर्थं येषां नेतॄणां दूरवाणी सम्भाषणानि परिशोधनां कर्तुं केरळराज्यगृहसंघस्य अनुमतिं पृच्छति स्म। ED परिशोधनवेलायाम् उपरि सूचितनेतारः तत्समये तत्रस्थाः आसन्। तैः साकं च जॉन् ब्रिटास् MP, भूतपूर्वमन्त्रिणः श्री शिवन्कुट्टी, श्री कडकम्पल्लि सुरेन्द्रन्, इतर नेतारश्च तत्र आसन्। नेतॄणाम् अनुवादं विना शताधिकाः आक्रमसक्ताः CPM अनुभाविनः आक्रमणं न कुर्युः इति अन्वेषणसंघस्य निगमनम्। धन्यवादः।